श्रीदुर्गायै नमः अध द्वितीयोऽध्यायः मध्यमचरित्रमु देवतलतेजमु देवि प्रादुर्भवंचुट महिषासुरसैन्यवध विनियोगः ॐ मध्यमचरित्रस्य विष्णुः ऋषिः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरीशक्तिः दुर्गाबीजम् वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मीप्रीत्यद्धं मध्यमचरित्रजपे विनियोगः ध्यानम् ॐ अक्षस्रक्परसु गदेषु कुलिसं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं जलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवेशैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महेशे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेश गरुडध्वजौ यथावृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाभिभवविस्तरं सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथामर्त्या महिषेण दुरात्मना एतद्वः कथितम् सर्वममरारिवै विचेष्टितं शरणं वः प्रपन्ना वधस्तस्य विचिन्त्यताम् इद्धं देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलं तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तद व्याप्तलोकत्रयं त्विषा तेजस्तेना जायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चा चाभवत् वारुणेन च चा जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा ध्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवां ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्यमुदं महिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्य इपिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथे शुधि वज्रमिन्द्रः समुत्पाद्य कुलिसादम कुलिसादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डुलुं समस्तरोमकूपेषु निजरस्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद् द्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरस्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः मायतातिमहता प्रतिशब्दो महान् अभूत् चुक्षुभुः सकला लोकाः समुद्राश्च च कम्पिरे सकलाश्च महीधरा जयेति देवाश्च मुदा तामूचुः सिंहवाहिनीं तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्स्थुहृदायुधाः आमेतदिति क्रोधा दाभाष्यमहिषासुरः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः स ततो देवीं व्याप्तलोकत्रयां त्विषा पादाक्रान्त्या न तुवं किरीटोल्लिखिताम्बरां क्षोभिता शेषपातालां धनुर्जानिस्वने नतां दिशो भुजसहस्रेण ततः प्रववृते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरम् महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः प्रथा नामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरसिलो मा महासुरः अयुतानां सतैः षड्भिर्बाष्कलो युयुधेरणे गजवाजिसहस्रौघैरनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्नयुध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुत सो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधोः संयुगे देव्या खड्गैः परशुपट्टिसैः केचिच्च चिक्षिपुः शक्तिः केचित् केचित पासां तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेष्वरी सोऽपि क्रुद्धो धृतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विवहुताशनः निःश्वासान्मुचेयांश्च युध्यमानारण्यम्बिका एव सद्यः सम्भूता सहस्रसः युयुधुस्ते परशुभिर्भिन्दिपालासि नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः पटहान् गणाः शङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद् द्विधाकृतास्तीक्ष्णैः खड्गपातैस्तथा परे निपातेन गदया भुविशेरते वेमुश्च केचिद्रुधिरं मुसलेन भृसंहताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तराश्च रौघेण कृताः केचिद्रणाजिरे श्येनानुकारिणः प्राणान् मुमुचुस्त्रिदसार्दनाः केषां चिद्बाहवश्चिन्नाश्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वक्षिचरणाः केचित् द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुद्धिता कबन्धायुयुधुर्देव्या गृहीतपरमायुधाः ननृतुश्चापरे तत्र युद्धे तुर्यलयाश्रिताः कबन्धाश्छिन्नशिरसः खड्गशिक्तृष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारणः शोणितौघा महानद्य सद्यस्तत्र प्रशुस्रुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्ये क्षयं यथा वह्निस्तृणदारुमहाचयम् स च सिंहो महानादमुत्सृजन्धुतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तु षुर्देवाः पुष्पवृष्टिमुचो दिवि देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यथैषां तु षुर्देवाः पुष्पवृष्टिमुचो दिवि ओ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये द्वितीयः